श्रीमन्नारायणीयं दशकं 86 साल्वो भैष्मी विवाहे यदुकुलविजित चन्द्रचूडाद् विमानं विन्दन् सौभं समायी त्वयि वसति कुरुं त्वत्पुरीमभ्यभाङ्क्षीत् प्रद्युम्नस्तं निरुन्धन् निखिलयदुभटैर्न्यग्रहीदुग्रवीर्यम् तस्यामात्यं द्युमन्तं व्यजनि च समरस् सप्तविंशत्यहान्तम् तावत्त्वं रामशाली त्वरितमुपगतः कण्ठितप्रायसैन्यं सौभेशं तं न्यरुद्धा स च किल गतया सार्गमभ्रंशयत्ते मायातातं व्यहिंसीद् अपि तव पुरतः तत्त्वयापिक्षणार्धं न ज्ञायीत्याहुरेके तदिदमवमतं व्यास एव न्यषेदीत् क्षिप्त्वा सौभं गदाचूर्णितमुदगनिधौ मंक्षु साल्वेऽपि चक्रेण उद्घृत्ते दन्तवक्त्रः प्रसभमभिपतन् अभ्यमुञ्चद्गधां ते कौमोदक्याहतोऽसौ अपि सुकृतनिधिश्चैद्यवत् प्रापदैक्यं सर्वेषामेव पूर्वं त्वयि धृतमनसां मोक्षणार्थोऽवतारः त्वय्यायाते तजाते किल कुरु सदसि द्यूतके सम्यतायाः क्रन्दन्त्या याज्ञसेन्या सकरुणमकृता चेलमालामनन्ताम् अन्नान्तप्राप्तशर्वां शजमुनिचकित द्रौपदी चिन्तितोत प्राप्तशाखानमश्नन् मुनिगणमकृतास्तृप्तिमन्तं वनान्ते युद्धोद्योगेतमन्त्रे मिलति सति वृतः फल्गुणेन त्वमेकः कौरव्ये दत्तसैन्यः करिपुरमगमो दौत्यकृत् पाण्डवार्तं भीष्मद्रोणातिमान्ये तव खलु वचने धिक्कृते कौरवेन व्यावृण्वन् विश्वरूपं मुनिसदसि पुरीं क्षोभयित्वा गतोऽभू जिष्णोस्त्वं कृष्णसूतः खलु समरमुखे बन्धुघाते दयालुं खिन्नं तं वीक्ष्य वीरं किमिदमयि सखे नित्य एकोऽयमात्मा को वद्य कोऽत्र हन्ता तदिह वदभियं प्रोज्ञ मय्यर्पितात्मा धर्म्यं युद्धं चरेति प्रकृतिमनयता दर्शयन् विश्वरूपम् सर्वधर्मान् परित्यज्य मामेकं शरणं व्रज अहं त्वां सर्वपापेभ्यः मोक्षम् इच्छामि मा शुचः भक्तोत्तंसेत भीष्मे तव धरणिभर क्षेपकृत्यैकसक्ते नित्यं नित्यं विबिन्धत् ययुतसमधिकं प्राप्तसाधे च पार्थे निःशस्त्रत्वप्रतिज्ञां विजहदरिवरं धारयन् क्रोधशाली वाधावन् प्राज्ञलिं तं नतशिरसमतो वीक्ष्य मोधादभागा युद्धे द्रोणस्य हस्ती स्थिररणभगदत्ते ऋतं वैष्णवास्त्रं वक्षस्या दत्तचक्रस्तगितरविमहा प्रार्थयत् सिन्धुराजं नागास्त्रे कर्णमुक्ते क्षितिमवनमयन् केवलं कृत्तमौलिं तत्रापि पार्थं किमिव नहि भवान् पाण्डवानामकार्षीत्
युद्धादौ तीर्थगामी सकलु हलधरो नैमिष क्षेत्रमृच्छन् अप्रत्युत्थायि सूत शयकृदतसुतं तत्पदे कल्पयित्वा यज्ञघ्नं बल्वलं पर्वणि परिधलयन् स्नाततीर्थोरनान्ते सम्प्राप्तो भीमदुर्योधन रणमशमं वीक्ष्य यातः पुरीते संसुप्त द्रौपदेय क्षपनहतधियं द्रौणिमेत्य त्वदुक्त्या तन्मुक्तं भ्राममस्त्रं समहृतविजयो मौलिरत्नं च जह्रे उच्छित्यै पाण्डवानां पुनरपि च विशत् युत्तरा गर्भमस्त्रे रक्षन्नङ्गुष्ठमात्रः किल जठरमगाश्चक्रपाणिर्विभो त्वम् धर्मौघं धर्मसूनो अपि दददखिलं छन्दमृत्युः स भीष्मः त्वां पश्यन् भक्तिभूम्नैव हि सपदि ययौ निष्कल ब्रह्मभूयं संव्याज्या ताश्वमेधैः त्रिभिरतिमहितैः धर्मजं पूर्णकामं सम्प्राप्तो द्वारकां त्वं पवनपुरपते पाहि मां सर्वरोगात् श्रीहरे नमः श्री పొన్ను గురువాయూరప్పనే శరణం శ్రీ చోటానిక్కரை భగవతి అమ్మయే శరణం ఆనంద చిన్మయనే శరణం నారాయణ అఖిల గురో భగవన్నమస్తే సర్వత్ర గోవింద నామ సంకీర్తనం గోవింద గోవింద